ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्याः द्वितीयभागस्य चतुस्त्रिंशः पाठः। चतुस्त्रिंशः अकारान्तः पुल्लिङ्गः, चतुस्त्रिंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनं। चतुस्त्रिंशः विशेषणं, पाठः विशेष्यः। चत्वारः च त्रिंशच्च चतुस्त्रिंशत्, चतुस्त्रिंशतां पूर्णः चतुस्त्रिंशः। 34वां पाठ। कालीयमर्दनम्। अकारान्तः नपुंसकलिङ्ग कालीयमर्दनशब्दः प्रथमा विभक्तिः एकवचनं। कालीयस्य मर्दनं, कालीयमर्दनं। कालीयकमर्दन। पुरा किल गोकुले वृन्दावने च भगवता कृष्णेन शैशवे यत्किमपि विहृतं तदवर्णनीयं खलु। पुरा अव्ययः, किल अव्ययः, गोकुले अकारान्तः नपुंसकलिङ्ग गोकुलशब्दः सप्तमी विभक्तिः एकवचनं। वृन्दावने अकारान्तः नपुंसकलिङ्ग वृन्दावनशब्दः सप्तमी विभक्तिः एकवचनं च अव्ययः। भगवता तकारान्तः पुल्लिङ्गः भगवत् शब्दः तृतीया विभक्तिः एकवचनं। कृष्णेन अकारान्तः पुल्लिङ्गः कृष्णशब्दः तृतीया विभक्तिः एकवचनं। शैशवे अकारान्तः पुल्लिङ्गः शैशवशब्दः सप्तमी विभक्तिः एकवचनं। यत् सर्वनाम नपुंसकलिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः। विहृतम् अकारान्तः नपुंसकलिङ्ग विहृतशब्दः प्रथमा विभक्तिः एकवचनं। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनम्। अवर्णनीयम् अकारान्तः नपुंसकलिङ्ग अवर्णनीयशब्दः प्रथमा विभक्तिः एकवचनं। खलु अव्ययः। भगवता विशेषणं, कृष्णेन विशेष्यः। गोकुलम गोकुलम तस्मिन् गोकुले। प्राचीन काल में गोकुल में और वृंदावन में भगवान कृष्ण के द्वारा शिशु अवस्था में जो कुछ भी क्रीड़ा किया गया वह अवर्णनीय है। सर्वमेव गोकुलम अनुरक्तम आसीत् तस्मिन् नंदात्मजे। सर्वम सर्वनाम नपुंसकलिङ्ग सर्वशब्दः प्रथमा विभक्तिः एकवचनम्। एव अव्ययः। गोकुलम् अकारान्तः नपुंसकलिङ्ग गोकुलशब्दः प्रथमा विभक्तिः एकवचनम्। अनुरक्तम् अकारान्तः नपुंसकलिङ्ग अनुरक्तशब्दः प्रथमा विभक्तिः एकवचनम्। आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तस्मिन् सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनं। नन्दात्मजे अकारान्तः पुल्लिङ्गः नन्दात्मज शब्दः सप्तमी विभक्तिः एकवचनम्। सर्वं विशेषणं, गोकुलं विशेष्यः। तस्मिन् विशेषणं नन्दात्मजे विशेष्यः। आत्मनः जायते इति आत्मजः। नन्दस्य आत्मजः नन्दात्मजः। तस्मिन् नन्दात्मजे। सारा ही गोकुल उस नंद के पुत्र पर अनुरक्त था। अपूर्वः कोऽप्ययं पुत्र इति तस्मिन् अस्निह्यत् वात्सल्यातिशयेन यशोदा। अपूर्वः अकारान्तः पुल्लिङ्गः अपूर्वशब्दः प्रथमा विभक्तिः एकवचनं। कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः। अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं। पुत्रः अकारान्तः पुल्लिङ्गः पुत्रशब्दः प्रथमा विभक्तिः एकवचनम्। इति अव्ययः। तस्मिन् सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनम्। अस्निह्यत् स्निह प्रीतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं। वात्सल्यातिशयेन अकारान्तः पुल्लिङ्गः वात्सल्यातिशयशब्दः तृतीया विभक्तिः एकवचनं। यशोदा आकारान्तः स्त्रीलिङ्गः यशोदा शब्दः प्रथमा विभक्तिः एकवचनम्। अपूर्वः कः अयं विशेषणानि। पुत्रः विशेष्यः। वात्सल्यस्य अतिशयः वात्सल्यातिशयः तेन वात्सल्यातिशयेन। न पूर्वः अपूर्वः।
यह कोई अपूर्व पुत्र है, ऐसा उस पर यशोदा ने बहुत अधिक वात्सल्य से स्नेह किया। असामान्योऽयं खेलनपटुर्वयस्य इति तमन्वगच्छन् सर्वे समवयस्काः गोपकुमाराः महता मित्रभावेन। असामान्यः अकारान्तः पुल्लिङ्गः, असामान्यशब्दः प्रथमा विभक्तिः एकवचनम्, अयं सर्वनामपुल्लिङ्ग, इदं शब्दः प्रथमा विभक्तिः एकवचनं, खेलनपटुः उकारान्तः पुल्लिङ्गः, खेलनपटुर्शब्दः प्रथमा विभक्तिः एकवचनं, वयस्यः अकारान्तः पुल्लिङ्गः, वयस्य शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः, तं सर्वनामपुल्लिङ्ग, तत् शब्दः द्वितीया विभक्तिः एकवचनम्, अन्वगच्छन् अनुपूर्वक गमलृ गतौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनं, सर्वे सर्वनाम पुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं, समवयस्काः अकारान्तः पुल्लिङ्गः, समवयस्कशब्दः प्रथमा विभक्तिः बहुवचनं, गोपकुमाराः अकारान्तः पुल्लिङ्गः, गोपकुमारशब्दः प्रथमा विभक्तिः बहुवचनं, महता तकारान्तः पुल्लिङ्गः, महत् शब्दः तृतीया विभक्तिः एकवचनं, मित्रभावेन अकारान्तः पुल्लिङ्गः, मित्रभावशब्दः तृतीया विभक्तिः एकवचनम्। असामान्यः अयं खेलनपटुः विशेषणानि वयस्यः विशेष्यः, सर्वे समवयस्काः विशेषणे गोपकुमाराः विशेष्यः, महता विशेषणं मित्रभावेन विशेष्यः। न सामान्यः असामान्यः खेलने पटुः खेलनपटुः, वयसा तुल्यः वयस्यः, समानं वयः यस्य सः समवयस्कः, ते समवयस्काः, गोपस्य कुमारः गोपकुमारः, ते गोपकुमाराः, मित्रस्य भावः मित्रभावः, तेन मित्रभावेन। असामान्य यह मित्र खेलने में निपुण, ऐसा सारे समवयस्क गोपकुमार बहुत मित्र भाव से उसके पीछे चले। अथ कदाचित वृंदावने बहुभिर्गोभिर्वत्सैः गोपैश्च परिवृतः कृष्णः यमुनायास्तटे क्रीडन् आसीत्। अथ अव्ययः कदाचित अव्ययः वृंदावने अकारान्तः नपुंसकलिङ्ग वृंदावन शब्दः सप्तमी विभक्तिः एकवचनं, बहुभिः उकारान्तः पुल्लिङ्गः बहुशब्दः तृतीया विभक्तिः बहुवचनं, गोभिः ओकारान्तः स्त्रीलिङ्गः गोशब्दः तृतीया विभक्तिः बहुवचनं, वत्सैः अकारान्तः पुल्लिङ्गः वत्सशब्दः तृतीया विभक्तिः बहुवचनं, गोपैः अकारान्तः पुल्लिङ्गः गोपशब्दः तृतीया विभक्तिः बहुवचनं, च अव्ययः परिवृतः अकारान्तः पुल्लिङ्गः परिवृतशब्दः प्रथमा विभक्तिः एकवचनं, कृष्णः अकारान्तः पुल्लिङ्गः कृष्णशब्दः प्रथमा विभक्तिः एकवचनं, यमुनायाः आकारान्तः स्त्रीलिङ्गः यमुनाशब्दः षष्ठी विभक्तिः एकवचनं, तटे अकारान्तः पुल्लिङ्गः तटशब्दः सप्तमे विभक्तिः एकवचनं, क्रीडन् तकारान्तः पुल्लिङ्गः क्रीडत् शब्दः प्रथमा विभक्तिः एकवचनम्, आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। बहुभिः विशेषणं गोभिः वत्सैः गोपैः विशेष्यः, परिवृतः विशेषणं कृष्णः विशेष्यः। किसी समय वृंदावन में बहुत सारे गायों, बछड़ों और गोपों से घिरा हुआ कृष्ण यमुना के तट पर खेल रहा था। क्रीड़ा प्रसंगेन समीपस्थे गभीरे जलाशये पतितस्तस्य कन्दुकः। क्रीड़ा प्रसंगेन अकारान्तः पुल्लिङ्गः क्रीड़ा प्रसंगशब्दः तृतीया विभक्तिः एकवचनं, समीपस्थे अकारान्तः पुल्लिङ्गः समीपस्थशब्दः सप्तमी विभक्तिः एकवचनं, गभीरे अकारान्तः पुल्लिङ्गः गभीरशब्दः सप्तमी विभक्तिः एकवचनं, जलाशये अकारान्तः पुल्लिङ्गः जलाशयशब्दः सप्तमी विभक्तिः एकवचनं, पतितः अकारान्तः पुल्लिङ्गः पतितशब्दः प्रथमा विभक्तिः एकवचनं, तस्य सर्वनामपुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं, कन्दुकः अकारान्तः पुल्लिङ्गः कन्दुकशब्दः प्रथमा विभक्तिः एकवचनं। समीपस्थे गभीरे विशेषणे जलाशये विशेष्यः।
पतितः विशेषणं कन्दुकः विशेष्यः। क्रीडायाः प्रसङ्गः क्रीडाप्रसङ्गः तेन क्रीडाप्रसङ्गेन। समीपे तिष्ठति इति समीपस्थः तस्मिन् समीपस्थे। जलस्य आशयः जलाशयः तस्मिन् जलाशये। खेलने के समय पास में स्थित गहरे जलाशय में उसका गेंद गिरा। कालीयो नाम महान् सर्पो अवसत् तस्मिन् ह्रदे। कालीयः अकारान्तः पुल्लिङ्गः कालीयशब्दः प्रथमा विभक्तिः एकवचनं नाम। नकारान्तः नपुंसकलिङ्गः नामन् शब्दः प्रथमा विभक्तिः एकवचनं। महान् तकारान्तः पुल्लिङ्गः महत् शब्दः प्रथमा विभक्तिः एकवचनं। सर्पः अकारान्तः पुल्लिङ्गः सर्पशब्दः प्रथमा विभक्तिः एकवचनम्। अवसत् वसनिवासे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तस्मिन् सर्वनामपुल्लिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं। ह्रदे अकारान्तः पुल्लिङ्गः ह्रदशब्दः सप्तमी विभक्तिः एकवचनं। कालीयः महान् विशेषणं सर्पः विशेष्यः। तस्मिन् विशेषणं ह्रदे विशेष्यः। उस तालाब में कालीय नाम का महान सर्प रहता था रहा। बहवो धेनवो वत्साश्च तेन हता इति तद्विषये श्रुता विविधाः कथाः गोपकुमारैः। बहवः उकारान्तः पुल्लिङ्गः बहुशब्दः प्रथमा विभक्तिः बहुवचनं। धेनवः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः प्रथमा विभक्तिः बहुवचनं। वत्साः अकारान्तः पुल्लिङ्गः वत्सशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः तेन सर्वनामपुल्लिङ्गः तत्शब्दः तृतीया विभक्तिः एकवचनं। हताः अकारान्तः पुल्लिङ्गः हतशब्दः प्रथमा विभक्तिः बहुवचनम् इति अव्ययः। तद्विषये अकारान्तः पुल्लिङ्गः तद्विषयशब्दः सप्तमी विभक्तिः एकवचनं। श्रुताः आकारान्तः स्त्रीलिङ्गः श्रुताशब्दः प्रथमा विभक्तिः बहुवचनं। विविधाः अकारान्तः पुल्लिङ्गः विविधशब्दः प्रथमा विभक्तिः बहुवचनं। कथाः आकारान्तः स्त्रीलिङ्गः कथाशब्दः प्रथमा विभक्तिः बहुवचनं। गोपकुमारैः अकारान्तः पुल्लिङ्गः गोपकुमारशब्दः तृतीया विभक्तिः बहुवचनं। बहवः विशेषणं धेनवः वत्साः विशेष्यः। हताः विशेषणं। श्रुताः विविधाः विशेषणे कथाः विशेष्यः। तस्य विषयः तद्विषयः तस्मिन् तद्विषये। गोपस्य कुमारः गोपकुमारः तैः गोपकुमारैः। उसके द्वारा बहुत सारे गाय और बछड़े मारे गए, ऐसा उसके विषय में नाना प्रकार की कथाएं गोपकुमारों के द्वारा सुनी गईं। सविषम जलम तेन कृतं समन्तात्। सविषम अकारान्तः नपुंसकलिङ्ग सविष शब्दः प्रथमा विभक्तिः एकवचनं। जलम अकारान्तः नपुंसकलिङ्ग जलशब्दः प्रथमा विभक्तिः एकवचनं। तेन सर्वनामपुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं। कृतम् अकारान्तः नपुंसकलिङ्ग कृतशब्दः प्रथमा विभक्तिः एकवचनं। समन्तात् अव्ययः। सविषम विशेषणं जलम विशेष्यः। उसके द्वारा चारों ओर विषयुक्त जल किया गया। स उरगः कथमपि निगृहीतव्य इति मनसि निश्चित्य कृष्णः क्रीडोपक्रमे समीपस्थं वृक्षम् आरोहत्। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम्। उरगः अकारान्तः पुल्लिङ्गः उरगशब्दः प्रथमा विभक्तिः एकवचनं। कथम् अव्ययः अपि अव्ययः। निगृहीतव्यः अकारान्तः पुल्लिङ्गः निगृहीतव्यशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। मनसि सकारान्तः नपुंसकलिङ्ग मनस् शब्दः सप्तमी विभक्तिः एकवचनं। निश्चित्य अव्ययः। कृष्णः अकारान्तः पुल्लिङ्गः कृष्णशब्दः प्रथमा विभक्तिः एकवचनं। क्रीडोपक्रमे अकारान्तः पुल्लिङ्गः क्रीडोपक्रमशब्दः सप्तमी विभक्तिः एकवचनं। समीपस्थम् अकारान्तः पुल्लिङ्गः समीपस्थशब्दः द्वितीया विभक्तिः एकवचनं। वृक्षम् अकारान्तः पुल्लिङ्गः वृक्षशब्दः द्वितीया विभक्तिः एकवचनम्। आरोहत् रुहबीजजन्मने प्रादुर्भावे च धातुः आङ्पूर्वक
रुहबेजजन्मने प्रादुर्भावे च धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। सः विशेषणम् उरगः विशेष्यः निगृहीतव्यः विशेषणम्। समीपस्थं विशेषणं वृक्षं विशेष्यः। क्रीडस्य उपक्रमः क्रीडोपक्रमः। तस्मिन् क्रीडोपक्रमे समीपे तिष्ठति इति समीपस्थः तं समीपस्थं। वह सांप किसी भी प्रकार पकड़ा जाना चाहिए ऐसा मन में निश्चय करके कृष्ण खेलने के प्रारंभ में समीप में स्थित वृक्ष पर चढ़ा। तस्य शाखायाश्च तस्मिन् हृदये आत्मानम् अपातयत्। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं शाखायाः आकारान्तः स्त्रीलिङ्गः शाखा शब्दः पंचमी विभक्तिः एकवचनं च अव्ययः तस्मिन् सर्वनाम पुल्लिंग तत्शब्दः सप्तमी विभक्तिः एकवचनं हृदये अकारान्तः पुल्लिङ्गः हृदशब्दः सप्तमी विभक्तिः एकवचनं आत्मानं नकारान्तः पुल्लिङ्गः आत्मन् शब्दः द्वितीया विभक्तिः एकवचनं अपातयत्। पत्लरे गतौ धातुः निजन्त लङ्लकार प्रथमपुरुषः एकवचनं। तस्मिन् विशेषणं हृदय विशेष्यः और उसकी शाखा से उस तालाब में अपने आप को गिराया। तेन भीताः सर्वे गोपसुताः उच्चैः आक्रोशन् इतस्ततश्च अधावन्। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं भीताः अकारान्तः पुल्लिङ्गः भीतशब्दः प्रथमा विभक्तिः बहुवचनं सर्वे सर्वनाम पुल्लिंग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं गोपसुताः अकारान्तः पुल्लिङ्गः गोपसुतशब्दः प्रथमा विभक्तिः बहुवचनं उच्चैः अव्ययः आक्रोशन्। आङ् पूर्व कृश आह्वाने रोदने च धातुः लङ्लकार प्रथमपुरुषः बहुवचनं इतस्ततः अव्ययः च अव्ययः अधावन् धावुकतिशुद्ध्योः धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। गोपस्य सुतः गोपसुतः ते गोपसुताः। उससे भयभीत सारे गोपसुत ऊंचा चिल्लाए और इधर उधर दौड़े। ततो महान कोलाहलो जातः ततः अव्ययः महान तकारान्तः पुल्लिङ्गः महत् शब्दः प्रथमा विभक्तिः एकवचनं कोलाहलः अकारान्तः पुल्लिङ्गः कोलाहल शब्दः प्रथमा विभक्तिः एकवचनं जातः अकारान्तः पुल्लिङ्गः जातशब्दः प्रथमा विभक्तिः एकवचनं। महान विशेषणं कोलाहलः विशेष्यः जातः विशेषणम्। उसके बाद महान कोलाहल हुआ। कालीयस्य हृदये मग्नः कृष्णः कथमधुना क्षेमेन निवर्तेत इति तेषां महती चिन्ता। कालीयस्य अकारान्तः पुल्लिङ्गः कालीयशब्दः षष्ठी विभक्तिः एकवचनं हृदये अकारान्तः पुल्लिङ्गः हृदशब्दः सप्तमी विभक्तिः एकवचनं मग्नः अकारान्तः पुल्लिङ्गः मग्नशब्दः प्रथमा विभक्तिः एकवचनं कृष्णः अकारान्तः पुल्लिङ्गः कृष्णशब्दः प्रथमा विभक्तिः एकवचनं कथम् अव्ययः अधुना अव्ययः क्षेमेण अकारान्तः पुल्लिङ्गः क्षेमशब्दः तृतीया विभक्तिः एकवचनं निवर्तेत निपूर्वक ऋतुवर्तने धातुः विधिलिङ्गलकार प्रथमपुरुषः एकवचनम् इति अव्ययः तेषां सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं महती ईकारान्तः स्त्रीलिङ्गः महती शब्दः प्रथमा विभक्तिः एकवचनं चिन्ता आकारान्तः स्त्रीलिङ्गः चिन्ता शब्दः प्रथमा विभक्तिः एकवचनम्। मग्नः विशेषणं कृष्णः विशेष्यः महती विशेषणं चिंता विशेष्यः। काली के तालाब में डूबा कृष्ण अब कैसे सुरक्षित निकले ऐसी उनकी बड़ी चिंता थी। अत्रांतरे व्रजमधावन केपि गोपबालाः न्यवेदयश्च यशोदायै तं वृत्तान्तम्। अत्र अव्ययः अंतरे अव्ययः व्रजम अकारान्तः पुल्लिङ्गः व्रजशब्दः द्वितीया विभक्तिः एकवचनम् अधावन् धावुगतिशुद्ध्योः धातुः लङ्लकार प्रथमपुरुषः बहुवचनं
के सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः बहुवचनम् अपि अव्ययः गोपबालाः अकारान्तः पुल्लिङ्गः गोपबालशब्दः प्रथमा विभक्तिः बहुवचनं न्यवेदयन् निपूर्वक विदचेतनाख्याननिवासेषु धातुः लङ्लकार प्रथमपुरुषः बहुवचनं च अव्ययः यशोदायै आकारान्तः स्त्रीलिङ्गः यशोदाशब्दः चतुर्थी विभक्तिः एकवचनं तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं वृत्तान्तम् अकारान्तः पुल्लिङ्गः वृत्तान्तशब्दः द्वितीया विभक्तिः एकवचनं गोपस्य बालः गोपबालः ते गोपबालाः इसी बीच कुछ गोप बालक व्रज को दौड़े और यशोदा से उस वृत्तांत को निवेदन किए। तम श्रुत्वा वृंदावनम आगच्छत सा भृशं दुःखविह्वला शतशो गोपिभिर्गोपैश्च परिवृता। तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं श्रुत्वा अव्ययः वृंदावनम् अकारान्तः नपुंसकलिङ्ग वृंदावनशब्दः द्वितीया विभक्तिः एकवचनं आगच्छत् गम आङ्पूर्वक गम्लृगतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं सा सर्वनाम स्त्रीलिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं भृशम् अव्ययः दुःखविह्वला आकारान्तः स्त्रीलिङ्गः दुःखविह्वला शब्दः प्रथमा विभक्तिः एकवचनं शतशः अव्ययः गोपीभिः ईकारान्तः स्त्रीलिङ्गः गोपी शब्दः तृतीया विभक्तिः एकवचनं गोपैः अकारान्तः पुल्लिङ्गः गोपशब्दः तृतीया विभक्तिः बहुवचनं परिवृताः अकारान्तः पुल्लिङ्गः परिवृतशब्दः प्रथमा विभक्तिः परिवृता आकारान्तः स्त्रीलिङ्गः परिवृता शब्दः प्रथमा विभक्तिः एकवचनं दुःखेन विह्वला दुःख विह्वला उसको सुनकर वृंदावन को आई वह बहुत दुख से पीड़ित सैकड़ों गोपियां और गोपों से घिर गई। अमुह्यच हृदतटे कृष्ण अदृष्ट्वा अमुह्यत मुह वैचित्ये धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः हृदतटे अकारान्तः पुल्लिङ्गः हृदतटशब्दः सप्तमी विभक्तिः एकवचनं कृष्णम् अकारान्तः पुल्लिङ्गः कृष्णशब्दः द्वितीया विभक्तिः एकवचनम् अदृष्ट्वा अव्ययः हृदस्य तटः हृदतटः तस्मिन् हृदतटे न दृष्ट्वा अदृष्ट्वा और नदी के तट पर कृष्ण को नहीं देखकर मूर्छित हुई। तदा सर्वे गोपजनाः प्रमुक्तकण्ठमरुदन् श्रीकृष्णं च प्रार्थयन्त। तदा अव्ययः सर्वे सर्वनाम पुल्लिंग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं गोपजनाः अकारान्तः पुल्लिङ्गः गोपजनशब्दः प्रथमा विभक्तिः एकवचनं प्रमुक्तकण्ठम् अव्ययः अरुदन् रुधिर अश्रुविमोचने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं श्रीकृष्णम् अकारान्तः पुल्लिङ्गः श्रीकृष्णशब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः प्रार्थयन्त प्रपूर्वक अर्थ उपयाच्यायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनं सर्वे विशेषणं गोपजनाः विशेष्यः गोपश्चासो जनश्च गोपजनः ते गोपजनाः। तब सारे गोपजन प्रमुक्त कंठ रोए और श्री कृष्ण से प्रार्थना किए। भो भगवन् त्वमसि विष्णुरवतारः भो अव्ययः भगवन् तकारान्तः पुल्लिङ्गः भगवत् शब्दः संबोधन प्रथमा विभक्तिः एकवचनं त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनम् असि असभुवि धातुः
लट्लकार मध्यमपुरुषः एकवचनं विष्णोः उकारान्तः पुल्लिङ्गः विष्णुशब्दः षष्ठीविभक्तिः एकवचनम् अवतारः अकारान्तः पुल्लिङ्गः अवतारशब्दः प्रथमाविभक्तिः एकवचनम्। हे भगवान, आप विष्णु के अवतार हैं। कथं तर्हि प्रणश्यसि स्वयं ईश्वरः सन्? कथम अव्ययः तर्हि अव्ययः प्रणश्यसि। णश अदर्शने धातुः लट्लकार मध्यमपुरुषः एकवचनं स्वयं अव्ययः ईश्वरः अकारान्तः पुल्लिङ्गः ईश्वरशब्दः प्रथमाविभक्तिः एकवचनं सन् तकारान्तः पुल्लिङ्गः सत् शब्दः प्रथमाविभक्तिः एकवचनम्। तो कैसे स्वयं ईश्वर होकर नष्ट हो रहे हैं? खलनिग्रहे प्रसिद्धं तव कौशलं सामर्थ्यं च। खलनिग्रहे अकारान्तः पुल्लिङ्गः खलनिग्रहः शब्दः सप्तमी विभक्तिः एकवचनं प्रसिद्धम् अकारान्तः नपुंसकलिङ्गः प्रसिद्धशब्दः प्रथमा विभक्तिः एकवचनं तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं कौशलम् अकारान्तः नपुंसकलिङ्गः कौशलशब्दः प्रथमा विभक्तिः एकवचनं सामर्थ्यम् अकारान्तः नपुंसकलिङ्गः सामर्थ्यशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। प्रसिद्धं विशेषणं कौशलं सामर्थ्यं विशेषणे। प्रसिद्धं विशेषणं कौशलं सामर्थ्यं विशेष्यौ। खलस्य निग्रहः खलनिग्रहः तस्मिन् खलनिग्रहे। खलनिग्रह में तेरा कौशल और सामर्थ्य प्रसिद्ध है। अतस्तं कालीयं यथोचितं दण्डयित्वा शीघ्रं बहिरागच्छ मातरं भक्तांश्चास्मान् जीवय। अतः अव्ययः तं सर्वनाम पुल्लिङ्गः तत्शब्दः द्वितीया विभक्तिः एकवचनं कालीयम् अकारान्तः पुल्लिङ्गः कालीयशब्दः द्वितीया विभक्तिः एकवचनं यथोचितम् अव्ययः दण्डयित्वा अव्ययः शीघ्रम् अव्ययः बहिः अव्ययः आगच्छ आङ्पूर्वक गमलरे गतौ धातुः लोट्लकार मध्यमपुरुषः एकवचनं मातरं ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः द्वितीया विभक्तिः एकवचनं भक्तान् अकारान्तः पुल्लिङ्गः भक्तशब्दः द्वितीया विभक्तिः बहुवचनं च अव्ययः अस्मान् सर्वनाम अस्मत् शब्दः द्वितीया विभक्तिः बहुवचनं जीवय जीव प्राणधारणे धातुः लोट्लकार मध्यमपुरुषः एकवचनं तं विशेषणं कालीयं विशेष्यः। इसलिए उस कालीय को यथोचित दंड देकर शीघ्र बाहर आओ और माता को और हम भक्तजनों को जीवित करो। इत्येवं बाष्पगद्गदं यावत्ते प्रार्थयन्ते तावन् महानालोडन शब्दो जातस्तस्मिन् हृदे इति अव्ययः एवं अव्ययः बाष्पगद्गदम् अव्ययः यावत् अव्ययः ते सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं प्रार्थयन्ते प्रपूर्वक अर्थ उपयाच्यायां धातुः लट्लकार प्रथमपुरुषः बहुवचनं तावत् अव्ययः महानालोडन शब्दः महान् तकारान्तः पुल्लिङ्गः महत् शब्दः प्रथमा विभक्तिः एकवचनं आलोडन शब्दः अकारान्तः पुल्लिङ्गः आलोडन शब्दः प्रथमा विभक्तिः एकवचनं जातः अकारान्तः पुल्लिङ्गः जातशब्दः प्रथमा विभक्तिः एकवचनं तस्मिन् सर्वनाम पुल्लिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं हृदे अकारान्तः पुल्लिङ्गः हृदशब्दः सप्तमी विभक्तिः एकवचनं महान् विशेषणम् आलोडन शब्दः विशेष्यः जातः विशेषणं तस्मिन् विशेषणं हृदे विशेष्यः। बाष्पैः गद्गदं बाष्पगद्गदम् आलोडनस्य शब्दः आलोडन शब्दः। ऐसे वे जितने में आंसुओं से गदगद होकर प्रार्थना करते हैं उतने में उस तालाब में महान आलोडन शब्द उत्पन्न हुआ। सहसेव प्रादुरासीत् श्रीकृष्णः कालीयस्य फणोपरि सलीलं नृत्यन्।
सहसा अव्ययः एव अव्ययः प्रादुः उकारान्तः पुल्लिङ्गः प्रादुशब्दः प्रथमा विभक्तिः एकवचनम् आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं श्रीकृष्णः अकारान्तः पुल्लिङ्गः श्रीकृष्णशब्दः प्रथमा विभक्तिः एकवचनं कालीयस्य अकारान्तः पुल्लिङ्गः कालीयशब्दः षष्ठी विभक्तिः एकवचनं फणोपरि अव्ययः सलीलम् अव्ययः नृत्यन् तकारान्तः पुल्लिङ्गः नृत्यत् शब्दः प्रथमा विभक्तिः एकवचनम् फणस्य उपरि फणोपरि लीलया सह सलीलम् श्रीकृष्ण काली के फण के ऊपर लीला से नृत्य करता हुआ अकस्मात ही प्रकट हुआ। संज्ञां प्रापिता यशोदा तादृशं कृष्णं दृष्ट्वा पुनरपि भयाकुला अमुह्यत्। संज्ञाम् आकारान्तः स्त्रीलिङ्गः संज्ञा शब्दः द्वितीया विभक्तिः एकवचनं प्रापिता आकारान्तः स्त्रीलिङ्गः प्रापिता शब्दः प्रथमा विभक्तिः एकवचनं यशोदा आकारान्तः स्त्रीलिङ्गः यशोदा शब्दः प्रथमा विभक्तिः एकवचनं तादृशम् अकारान्तः पुल्लिङ्गः तादृश शब्दः प्रथमा विभक्तिः द्वितीया विभक्तिः एकवचनं कृष्णम् अकारान्तः पुल्लिङ्गः कृष्णशब्दः द्वितीया विभक्तिः एकवचनं दृष्ट्वा अव्ययः पुनः अव्ययः अपि अव्ययः भयाकुला आकारान्तः स्त्रीलिङ्गः भयाकुला शब्दः प्रथमा विभक्तिः एकवचनम् अमुह्यत् मुह वैचित्ये धातुः लङ्लकार प्रथमपुरुषः एकवचनम् प्रापिता विशेषणं यशोदा विशेष्यः तादृशं विशेषणं कृष्णं विशेष्यः। संज्ञा को प्राप्त हुई यशोदा उस प्रकार के कृष्ण को देखकर फिर भी भय से आकुल मूर्छित हुई। ततः सर्वैर्गोपगणैः पुनश्च प्रार्थितः श्रीकृष्णस्तं कालीयं निर्विषं कृत्वा सुदूरं गन्तुमादिश्य च नदीतीरं प्राप्तः। ततः अव्ययः सर्वैः सर्वनामपुल्लिङ्ग सर्वशब्दः तृतीया विभक्तिः बहुवचनं गोपगणैः अकारान्तः पुल्लिङ्गः गोपगणशब्दः तृतीया विभक्तिः बहुवचनं पुनः अव्ययः च अव्ययः प्रार्थितः अकारान्तः पुल्लिङ्गः प्रार्थितशब्दः प्रथमा विभक्तिः एकवचनं श्रीकृष्णः अकारान्तः पुल्लिङ्गः श्रीकृष्णशब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनामपुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं कालीयम् अकारान्तः पुल्लिङ्गः कालीयशब्दः द्वितीया विभक्तिः एकवचनं निर्विषम् अकारान्तः पुल्लिङ्गः निर्विषशब्दः द्वितीया विभक्तिः एकवचनं कृत्वा अव्ययः सुदूरम् अकारान्तः नपुंसकलिङ्ग सुदूरशब्दः द्वितीया विभक्तिः एकवचनं गन्तुम् अव्ययः आदिश्य अव्ययः च अव्ययः नदीतीरम् अकारान्तः नपुंसकलिङ्ग नदीतीरशब्दः द्वितीया विभक्तिः एकवचनं प्राप्तः अकारान्तः पुल्लिङ्गः प्राप्तशब्दः प्रथमा विभक्तिः एकवचनं सर्वैः विशेषणं गोपगणैः विशेष्यः प्रार्थितः विशेषणं श्रीकृष्णः विशेष्यः तं विशेषणं कालीयं विशेष्यः निर्विषं विशेषणम्। गोपस्य गणः गोपगणः गोपाणां गणः गोपगणः तैः गोपगणैः निर्गतं विषं यस्य सः निर्विषः तं निर्विषम् सुष्ठु दूरं सुदूरं नद्याः तीरं नदीतीरं तत् नदीतीरम्। उसके बाद सभी गोपगणों के द्वारा फिर प्रार्थित किया हुआ श्री कृष्ण उस कालीय को निर्विष करके दूर जाने के लिए आदेश दे करके नदी तट को प्राप्त हुआ। भूयोपि संज्ञां लब्ध्वा यशोदा यदा स्वनंदनं पार्श्वे अपश्यत् तदा सानंदं तमालिंगत। भूयः अव्ययः अपि अव्ययः संज्ञाम् आकारान्तः स्त्रीलिङ्गः संज्ञा शब्दः द्वितीया विभक्तिः एकवचनं लब्ध्वा
अव्ययः यशोदा आकारान्तः स्त्रीलिङ्गः यशोदा शब्दः प्रथमा विभक्तिः एकवचनं यदा अव्ययः स्वनन्दनं नकार अकारान्तः पुल्लिङ्गः स्वनन्दनशब्दः द्वितीया विभक्तिः एकवचनं पार्श्वे अव्ययः अपश्यत् दृशिर्प्रेक्षणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं तदा अव्ययः सानन्दम् अव्ययः तं सर्वनामपुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनम् अलिङ्गत् आलिङ्गत् आङ्पूर्वक लिगि गत्यर्थः धातुः लङ्लकार प्रथमपुरुषः एकवचनम् स्वस्य नन्दनः स्वनन्दनः तं स्वनन्दनम् आनंदेन सह सानंदम। फिर भी जब यशोदा चेतना को प्राप्त होकर अपने पुत्र को पास में देखी तब आनंद के साथ उसको आलिंगन किया। मुहुर्मुहुः कोमलम तस्य वदनम अचुम्बत्। मुहुर्मुहुः अव्ययः कोमलम अकारान्तः नपुंसकलिंग कोमल शब्दः द्वितीया विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं वदनम् अकारान्तः नपुंसकलिंग वदन शब्दः द्वितीया विभक्तिः एकवचनम् अचुम्बत्। चुबि वक्त्र संयोगे धातुः लङ्लकार प्रथमपुरुषः एकवचनं कोमलम विशेषणं वदनम विशेष्यः। बार बार उसके कोमल मुख को चूमी। अश्रुधाराभिश्च तमसिंचत्। अश्रुधाराभिः आकारान्तः स्त्रीलिङ्गः अश्रुधारा शब्दः तृतीया विभक्तिः बहुवचनं च अव्ययः तं सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनम् असिंचत्। शिचक्षरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। अश्रुणः धारा अश्रुधारा ताभिः अश्रुधाराभिः और अश्रुधाराओं के द्वारा उसको सींची। निराबाधम श्रीकृष्णं पुनरागतं वीक्ष्य सर्वं गोकुलम् आनन्दितम् आसीत्। निराबाधम अकारान्तः पुल्लिङ्गः निराबाध शब्दः द्वितीया विभक्तिः एकवचनं श्रीकृष्णम् अकारान्तः पुल्लिङ्गः श्रीकृष्ण शब्दः द्वितीया विभक्तिः एकवचनं पुनः अव्ययः आगतम् अकारान्तः पुल्लिङ्गः आगत शब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः सर्वं सर्वनाम नपुंसकलिंग सर्वशब्दः प्रथमा विभक्तिः एकवचनं गोकुलम् अकारान्तः नपुंसकलिंग गोकुल शब्दः प्रथमा विभक्तिः एकवचनम् आनन्दितम् अकारान्तः नपुंसकलिंग आनन्दित शब्दः प्रथमा विभक्तिः एकवचनम् आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। निराबाधं विशेषणं श्रीकृष्णं विशेष्यः। आगतं विशेषणं सर्वं विशेषणं गोकुलं विशेष्यः। आनन्दितं विशेषणं निर्गता बाधा यस्य सः निराबाधः तम निराबाधम। फिर आए हुए बाधा रहित श्री कृष्ण को देखकर सारा गोकुल आनंदित हुआ। इत्थम कालीयात् गोकुलं रक्षितवान् लोकोत्तर पराक्रमः सह कुमारः। इत्थम अव्ययः कालीयात् अकारान्तः पुल्लिङ्गः कालीय शब्दः पंचमी विभक्तिः एकवचनं गोकुलम् अकारान्तः नपुंसकलिंग गोकुल शब्दः द्वितीया विभक्तिः एकवचनं रक्षितवान् तकारान्तः पुल्लिङ्गः रक्षितवत् शब्दः प्रथमा विभक्तिः एकवचनं लोकोत्तर पराक्रमः अकारान्तः पुल्लिङ्गः लोकोत्तर पराक्रम शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं कुमारः अकारान्तः पुल्लिङ्गः कुमार शब्दः प्रथमा विभक्तिः एकवचनम्। लोके उत्तरः लोकोत्तरः लोकोत्तरश्चासो पराक्रमश्च लोकोत्तर पराक्रमः। लोकोत्तर पराक्रमः सः विशेषणे कुमारः विशेष्यः। इस प्रकार वह लोकोत्तर पराक्रम कुमार कालीय से गोकुल की रक्षा की। इति 35 पाठः।